देव अवसागमान्निहा भद्रं करेभिः सुरयाम देव भद्रं पश्येमा च विरजताः स्थिरैरङ्ग्रैर्दुषभागं शतनाभिर्वसेमहि देवहितं यदायुः शतमेनु सदद अन्त्यदेवा जतानचक्रा जलसं तनूनां पुत्रासो यथा पितरा भवन्ति मानो मध्यादिकतायुगन्तः अदति द्यौदधिरन्तधिझमदधिर्माता सविता सपुत्र विश्वे देवा अदतिः पञ्च जना अदतिर्जातमदति जनित्रम्मा ॐ ध्येयो शान्तिरन्तरिक्षगुं शान्ति पृथिवी शान्तिदापः शान्तिवोकधयः शान्ति वनस्पतयः शान्ति विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वगं शान्ति शान्तिदेव शान्ति सामा शान्तिरेति यतो यतः समेहसे ततो न अभयं तन्नः तद्व्रजाभ्यो भयं नः पशुभ्यः सुस्थिर्भवतु श्रीमन्महागणाधिपतये नमः। तदेव लग्नं सुदिनं तदेव ताराबलं च